श्रीमद् रामायणे युद्धकाण्डे 31 सर्गः। शिरस्यञ्जलिमादाय कैकेय्यानन्दवर्धनः पपाशे भरतोश्चेष्टं रामं सत्यपराक्रमम्। पूजिता मामिका माता दत्तं राज्यमिदं मम, तद्ददामि पुनस्तुभ्यं यथा त्वमददा मम। धुरवेगाकिनान्यस्ता वृषभेन बलीयसा, किशोरीव गुरुं भारं न वोढुमहामुत्सहे। वारिवेगेन मगता भिन्नः सेतुरिवक्षरन्, दुर्बन्धनमिदं मन्ये राजाश्चित्रमसंवृतम्। गतिं कर इव स्वस्य हंसस्यैव च वायसः, नान्वेतुमुत्सहे राम तव मार्गमरिन्दम। यथा चारोपितो वृक्षो जातश्चान्तर्निवेशने, महां च सुदुरारोहो महास्कन्धप्रशाखवान्। सीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन्, तस्य नानुभवेदर्थं यस्य हेतुः सरोपितः। येषोपमा महाभागोतमर्थं वेत्तुमर्हसि, यद्यस्मान्मनुजेन्द्रत्वं भक्तान् प्रीत्यान्न साधिः। जगदध्याभिषिक्तं त्वामनुपश्यतु सर्वतः, प्रतपन्तमिवादित्यं मध्याग्ने दीप्ततेजसम्। तुर्यसङ्घातितो सङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः, मधुरैर्गीतशब्दैश्च प्रतिभूत्य स्वराघवा। यावदावर्तते चक्रं यावती च वसुन्धरा, तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तय। भरतस्य वचः श्रुत्वा रामः परपुरञ्जयः, तथेति प्रतिचक्राः निशसादासने शुभे। ततस्यत्रघ्नुवचनान्निपुणाः श्मश्रुवर्धकाः, सुखहस्ता सुशीघ्राश्च राघवं पर्युपासता। पूर्वं तु भरते स्नाते लक्ष्मणे च महाबले, सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे। विशोधितजटस्नातश्चित्रमाल्यानुलेपनः, महार्घवसनो रामस्तस्थौ तत्र श्रियाज्वलन्। प्रतिकर्म च रामस्य कारयामास वीर्यवान्, लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्धनः। प्रतिकर्म च सीताया सर्वा दशरथस्त्रियः, आत्मनैव तथा चक्रुर्मनस्विन्यो मनोहरम्। ततो वानरपत्नीनां सर्वासामेव शोभनम्, चकार यत्नात् कौसल्या प्रकृष्टा पुत्रलालसा। ततस्यत्रघ्नुवचनः सुमन्त्रो नाम सारथिः, योजयित्वाभिचक्राम रथं सर्वाङ्गशोभनम्। अर्कमण्डलसङ्काशं दिव्यं दृष्ट्वा रथोत्तमम्, आरुरोह महाबाहुर्रामः सत्यपराक्रमः। सुग्रीवो हनुमांश्चैव महेन्द्रसदृशद्युति, स्नातौ दिव्यनिभैर्वस्त्रैर्जग्मतुः शुभकुण्डलौ। वराभरणसम्पन्ना ययुस्ताः शुभकण्डलाः, सुग्रीवपत्न्यः सीता च द्रष्टुं नगरमुत्सुकाः। अयोध्यायां तु सचिवा राज्ञो दशरथस्य ये, पुरोहितं पुरस्कृत्य मन्त्रयामासुरर्थवतो। अशोको विजयश्चैव सुमन्त्रश्चैव सङ्गताः, मन्त्रयन् रामवृद्ध्यर्थं नगरस्य च। सर्वमेवाभिषेकार्थं जयाहर्ष्य महात्मनः, कर्तुमर्हद रामस्य यद्यन्मङ्गलपूर्वकम्। इति ते मन्त्रिणः सर्वे सन्दिश्यतु पुरोहितं, नगरां निर्ययुस्तूर्णं रामदर्शनबुद्धयः। हरियुक्तं सहस्राक्षो रथमिन्द्र इवानखः, प्रययौ रथमास्ताय रामो नगरमुत्तमम्
जग्राह भरतोरस्मिन् शत्रुघ्नुश्चन्द्रमाददे लक्ष्मणो व्यजनं तस्य मूर्ध्निसम्पर्यविजयतो श्वेतं च वालव्यजनं जग्राह पुरतस्थितः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः ऋषिसङ्घैस्तदाकाशे दैवैश्च समुरत्कणैः स्तूयमानस्य रामस्य शुश्रुणे मधुरध्वनिः ततः शत्रुञ्जयं नाम कुञ्जरं पर्वतोपमम् आरुरोहमहातेजः सुग्रीवप्लवगर्षभः नवनागसहस्राणि ययुरास्ताय वानराः मानुषं विग्रहं कृत्वा सर्वाभरणभूषिताः शङ्खशब्दप्रणादैश्च दुन्दुभीनां च निस्वनैः प्रययौ पुरुषव्याघ्रस्तां पुरीं हर्यमालिनीम् दद्रुसुस्ते समायान्तं राघवं सपुरःसरम् विराजमानं वपुषा रथेनातिरथं तदा ते वर्धयित्वा काकुत्स्थं रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानं भ्रातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिर्भृतः श्रिया विरुरुचे रामो नक्षत्रैरिव चन्द्रमाः सपुरोगामिभिस्तूर्यैः स्थालस्त्वस्तिकपाणिभिः प्रव्याकरद्भिर्मुदितैर्मङ्गलानि ययौ वृतः अक्षतं जातरूपं च गावः कन्यास्तथा द्विजाः नरामोदकहस्ताश्च रामस्य पुरतो ययुः सख्यं च रामः सुग्रीवे प्रभावं चानिलात्मजे वानराणां च तत्कर्म राक्षसानां च तद्फलं विभीषणस्य संयोगमाचचक्षे च मन्त्रिणाम् श्रुत्वा तु विस्मयं जग्मुरयोध्यापुरवासिनः द्युतिमाने तदाख्याय रामो वानरसंवृतः हृष्टपुष्टजनाकीर्णामयोध्यां प्रविवेशः ततो ह्यभ्युश्चयन् पौराः पताकास्ते गृहे गृहे ऐक्ष्वाकाध्युषितं रम्यमाससादपितुर्गृहम् अथ ब्रवीद्राजसुतो भरतं धर्मीणां वरम् अर्थोपहितया वाचा मधुरं रघुनन्दनः पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैकेयीमभिवाद्य च यश्च मद्भवनं श्रेष्ठं सासूकवनिकं महतो मुक्ता वैढूर्यसङ्कीर्णं सुग्रीवाय निवेदय तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पाणौ गृहीत्वा सुग्रीवं प्रविवेशतमालयम् ततस्तैलप्रदीपां च पर्यङ्कास्तरणानि च गृहीत्वा विविशुक्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महातेजः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो सौवर्णान् वानरेन्द्राणां चतुर्णां चतुरोखटान् ददौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् यथा प्रत्यूषसमये चतुर्णां सागराम्भसाम् पूर्णैर्घटैः प्रतीक्षत्वं तथा कुरुत वानराः एवमुक्ता महात्मानो वानरा वारणोपमा उत्पेतुर्गगनं शीघ्रं गरुडानिव शीघ्रगाः जाम्बवांश्च हनुमांश्च वेगदर्शी च वानराः वृषभश्चैव कलशान् जलपूर्णानधानयन् नदीशतानां पञ्चानां जलकुम्भेषु चाकरन् पूर्वात् समुद्रात् कलशं जलपूर्णमधानयतो
सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितम् वृषभो दक्षिणात्तूर्णं समुद्राजलमाहरतु रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटम् गवयः पश्चिमात्तो यमाजहार स्महार्णवातु रत्नकुम्भीरमकतासीतं मारुतविक्रमः उत्तराश्च जलं शीघ्रं गरुडानिलविक्रमः आजहार सधर्मात्मा नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैरानीतं प्रेक्षतज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सखा पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च न्यवेदयतु ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सखा रामं रत्नमयी पीठे सकसीतं यवेशयतु वसिष्ठो वामदेवश्च जापालिरथकास्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अभ्यषिञ्चन्नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तथा योध्यश्चैवाभ्यषिञ्चस्ते संहृष्टाः अनगमैः सर्वौषधिरसैर्दिव्यैर्देवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ब्रह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितम् अभिषिक्तः पुरायेन समनुस्तं दीप्ततेजसम् तस्यान्ववाये राजानक्रमाद्येनाभिषेचिताः सभायां हेमक्लब्धायां शोभितायां महाजनैः रत्नैर्नानाविधैश्चैव चित्रितायां सुशोभनैः नानारत्नमये पीठे कल्पयित्वा यथाविधि किरीटेन ततः पञ्चात्वसिष्ठेन महात्मना ऋत्विविग्भूषणैश्चैव समयोक्षतराघवः छत्रं तु तस्य जग्राह शत्रुघ्नः पाण्डुरं शुभम् श्वेतं च वालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्काशं वालव्यजनमुत्तमम् पृष्ठो रामस्य जग्राह राक्षसेन्द्रो विभीषणः मालां ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ददौ वायुर्वासवेन च प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताकारं नरेन्द्राय ददौ शक्रप्रचोदितः प्रजगुर्देव गन्धर्वान् ऋतुश्चाप्सरो गणाः अभिषेके ददर्हस्य तदा रामस्य धीमतः भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवु राघवोत्सवे सहस्रशतमास्वानां धेनूनां च गवां तथा ददौ शतं नृपान् पूर्वं द्विजेभ्यो मनुजर्षभः सहस्रशतमस्वानां धेनूनां च गवां तथा ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः 30 कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अकरस्मि प्रतीकासां काञ्चनीं मणिविग्रहां सुग्रीवाय स्रजं दिव्यां प्रायश्चन्मनुजर्षभः वैडूर्यमणिचिते च वज्ररत्नविभूषिते वालिपुत्राय धृतिमानङ्गदायाङ्गदे ददौ मणिप्रवरजुष्टं च मुक्ताकारमनुत्तमं
सीतायै प्रददौ रामचन्द्ररश्मिसमप्रभम् अरजेवाससी दिव्ये सुभान्याभरणानि च अवीक्षमाणा वैदेही प्रददौ वायुसूनन्वे अवमुत्याच्मनः कण्ठार्धारं जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारं च मुहुर्मुहुः तामिङ्गितग्नः सम्प्रेक्ष्य भभाषे जनकात्मजां प्रदेहि सुभगे हारं यस्य तुष्टासि भाविनी पौरुषं विक्रमो बुद्धिर्यस्मिन्नेतानि सर्वसखाम् ददौ स वायुपुत्राय तं हारमसि तीक्ष्णं हनुमांस्तेन हारेण सुशुभे वानरर्षभः चन्द्रांसु जय गौरेण श्वेताभ्रेण यथाचलः ततोद्विविधमैन्दाभ्यां नीलाय च परं तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्ववानरवृताश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजिताः विभीषणोऽथ सुग्रीवो हनुमान् जाम्बवांस्तथा सर्ववानरमुख्याश्च रामेणाक्लिष्टकर्मणा यथार्हं पूजिताः सर्वैः कामैरत्नैश्च पुष्कलैः प्रकृष्टमनसः सर्वे जग्मुरीव यथा गतम् नत्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः विस्पृष्टा पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनम् लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः स राज्यमखिलं शासन्निहतारिर्महायशाः राघवः परमोदारस्य शास परमरया मुदा उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवश्चलः आतिष्ठ धर्मज्ञमया सखे मां गां पूर्वराजात्युषितां बलेन तुल्यं मया त्वं पितृभिर्धृताया तां यौवराजेधुर मुद्वहस्व सर्वात्मना पर्यनुनीयमानो यथा न सौमित्रिरुपैति योगम् नियुज्यमानो विजयौवराजे ततोऽभ्यषिञ्चत् भरतं महात्मा पौण्डरीकाश्वमेधाभ्यां वाजपेयेन च सकृतो अन्यैश्च विविधैर्यज्ञैरजयत् पार्थिवर्षभः राज्यं दशसहस्राणि प्राप्य वर्षाणि राघवः शताश्वमेधा नाचक्रे सदस्वान् भूरि दक्षिणान् आचानुलम्बबाहुः समः स्कन्दः प्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयतु राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ये बहुविधैर्यज्ञैः ससुहृत्नातिबान्धवः न पर्यदेवन् विधवा न च व्यालकृतं भयं न व्याधिजं भयं वापि रामे राज्यं प्रशासति नित्यस्युरभवल्लोको नानर्थः कञ्चिदस्पृशतु न च स्म वृद्धा बालानां प्रेतकार्याणि कुर्वते सर्वं मुदितमे वासीत् सर्वो धर्मो धर्मपरो भवतु राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः विनिरामया विशोकाश्च रामे राज्यं प्रशासति रामो रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूत् रामे राज्यं प्रशासति नित्यपुष्पा नित्यफलास्तरवः स्कन्धविष्कृतविस्तृताः काले वर्षे च पर्जन्यः सुखस्पर्शश्च मारुतः
ब्राह्मणक्षत्रिया वैश्या शूद्रालोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरीव कर्मभिः आसन् प्रजाधर्मरता वारामे शासति नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि शतवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयतु धन्यं यशस्यमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतम् यक्मटिः शृणुयाल्लोके नरः पापाद्विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनम् महीं विजयते राजा रिपुंश्चाप्यधितिष्ठति राघवेन यथा माता सुमित्रा लक्ष्मणेन च भरतेनैव कैकेयी जीवपुत्रास्तथा स्त्रियः श्रुत्वा रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्यमार्षं वाल्मीकिना कृतं श्रद्धानोजितक्रोधो दुर्गाण्यतितरस्त्यसौ समागमं प्रवासान्ते लभते चापि बान्धवैः पार्थितां च वरान् सर्वान् प्राप्नुयादिह राघवातु श्रवणेन सुरा सर्वे प्रीयन्ते सम्प्रसृण्वताम् विनायकाश्च श्राव्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेत महीं राजा प्रवासी स्वस्तिमान् व्रजेतु श्रियो रजस्वला श्रुत्वा पुत्रान् सूयुरमनुत्तमान् पूजयं च पटंश्चेममितिहासं पुरातनं सर्वपापात् प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यं श्रोतव्यं क्षत्रियै द्विजातु ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृष्णं शृण्वतः पठतस्तदा प्रीयते सततं रामः सखि विष्णुः सनातनः आदिदेवो महाबाहुर्हरिर्नारायणः प्रभुः कुटुम्बवृद्धिं धनधान्यवृद्धिं श्रेयश्च मुख्याः सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्दं प्राप्नोति सर्वां भुवि चार्धसिद्धिम् आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्यमेतन्नियमेन सद्भिराख्यानमोजस्करवृद्धिकामैः एवमेतत्पुरा वृत्तमाख्यानं भद्रमस्तु बका प्रव्याहरत विस्त्रब्धं बलं विष्णुः प्रवर्धताम् देवाश्च सर्वे तुष्यन्ति ग्रहणाश्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये चेमां संहितां ऋषिणा कृतां लेखयन्तीह च नरास्तेषां वासस्त्रिविष्णवे विष्णवे इति श्रीमद् रामायणे युद्धकाण्डे 31-तमः सर्गः। ॐ शान्तिः शान्तिः शान्तिः।